शृण्वन्ति श्रोणाममृतस्य गोपाम् पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजोर्याम् प्रतीचीमेनागुं हविषा गजावः त्रेधा विष्णुरुगाजो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तच्छ्रोणैति श्रव इच्छमाना पुण्यग्श्लोकं गजपानाय कृण्वती गृणाहि घृतवती सवितराधिपत्यैः पकस्वतीरं तिराशानो अस्तु। ध्रुवादशां विष्णुपत्न्यघोरास्येषा नासहसो यामनोता बृहस्पतिर्मातरिष्वोत वागः सन्धुवाना वाता अभिनो गृह्णन्तु। विष्टम्बो दिवो धरुणः पृथिव्या अस्येषा नाजगतो विष्णुपत्नी सप्रतसभां मे गोपाय ये च सभ्याः सभासतः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम्। अहे बुद्ध्रियमन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः ऋचः सामानिगजोगुंषि साहि श्रीरमृता सताम्। ॐ महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीलाः प्रचोदयात्। हरिः ॐ।